श्रीशिवस्तोत्रम् असित उवाच। जगद्गुरु नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्युर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्युरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीत गुणाधार गुणबीज गुणात्मक गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रं च पुलकाञ्चितविग्रहः। अशतेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः। स लभेद् वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं दरिद्रो भवेद् धनाढ्यो मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इहलोके सुखं भुक्त्वा यान्त्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। जगद्गुरु नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्युर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्युरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीत गुणाधार गुणबीज गुणात्मक गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रं च पुलकाञ्चितविग्रहः। अशतेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः। स लभेद् वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं दरिद्रो भवेद् धनाढ्यो मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इहलोके सुखं भुक्त्वा यान्त्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। जगद्गुरु नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्युर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्युरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीत गुणाधार गुणबीज गुणात्मक गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रं च पुलकाञ्चितविग्रहः। अशतेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः। स लभेद् वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं दरिद्रो भवेद् धनाढ्यो मूको भवति पण्डितः।
अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इहलोके सुखं भुक्त्वा यान्त्यन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम् जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः मृत्युर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्युरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते कालरूपं कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते गुणातीत गुणाधार गुणबीज गुणात्मक गुणीश गुणिनां बीज गुणिनां गुरवे नमः ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रं च पुलकाञ्चितविग्रहः अशतेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद् वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं दरिद्रो भवेद् धनाढ्यो मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इहलोके सुखं भुक्त्वा यान्त्यन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम् जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः मृत्युर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्युरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते कालरूपं कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते गुणातीत गुणाधार गुणबीज गुणात्मक गुणीश गुणिनां बीज गुणिनां गुरवे नमः ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रं च पुलकाञ्चितविग्रहः अशतेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद् वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं दरिद्रो भवेद् धनाढ्यो मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इहलोके सुखं भुक्त्वा यान्त्यन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम् जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः मृत्युर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्युरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते कालरूपं कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते गुणातीत गुणाधार गुणबीज गुणात्मक गुणीश गुणिनां बीज गुणिनां गुरवे नमः ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रं च पुलकाञ्चितविग्रहः अशतेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद् वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं
दरिद्रो भवेत् धनाढ्यो मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इहलोके सुखं भुक्त्वा यान्त्यन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमं जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः मृत्युर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्युरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते कालरूपं कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते गुणातीत गुणाधार गुणबीज गुणात्मक गुणीश गुणिनां बीज गुणिनां गुरवे नमः ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रं च पुलकाञ्चितविग्रहः अशतेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद् वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं दरिद्रो भवेत् धनाढ्यो मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इहलोके सुखं भुक्त्वा यान्त्यन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमं जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः मृत्युर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्युरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते कालरूपं कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते गुणातीत गुणाधार गुणबीज गुणात्मक गुणीश गुणिनां बीज गुणिनां गुरवे नमः ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रं च पुलकाञ्चितविग्रहः अशतेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद् वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं दरिद्रो भवेत् धनाढ्यो मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इहलोके सुखं भुक्त्वा यान्त्यन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमं जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः मृत्युर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्युरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते कालरूपं कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते गुणातीत गुणाधार गुणबीज गुणात्मक गुणीश गुणिनां बीज गुणिनां गुरवे नमः ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रं च पुलकाञ्चितविग्रहः अशतेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः
स लभेद् वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं दरिद्रो भवेद् धनाढ्यो मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इहलोके सुखं भुक्त्वा यान्त्यन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमं जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः मृत्युर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्युरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते कालरूपं कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते गुणातीत गुणाधार गुणबीज गुणात्मक गुणीश गुणिनां बीज गुणिनां गुरवे नमः ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रं च पुलकाञ्चितविग्रह अशतेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद् वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं दरिद्रो भवेद् धनाढ्यो मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इहलोके सुखं भुक्त्वा यान्त्यन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमं जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः मृत्युर्मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्युरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते कालरूपं कलयतां कालकालेशकारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते गुणातीत गुणाधार गुणबीज गुणात्मक गुणीश गुणिनां बीज गुणिनां गुरवे नमः ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रं च पुलकाञ्चितविग्रह अशतेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद् वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं दरिद्रो भवेद् धनाढ्यो मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इहलोके सुखं भुक्त्वा यान्त्यन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्